समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। एकचक्रो रथो यस्य दिव्य कनकभूषितः स मे भवतु सुप्रीतः पद्महस्तो दिवाकरः। अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते आदिदेव नमस्तुभ्यं आदिदेव सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं प्रणमाम्यहम् तं सूर्यं प्रणमाम्यहम् तं सूर्यं प्रणमाम्यहम् तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्
ब्रह्म विष्णु महेश्वरं त्रैगुण्यं च महाशूरं ब्रह्म विष्णु महेश्वरं महापापहरं देवं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहम् गृहीतं तेजःपुञ्जं च गृहीतं तेजःपुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहम् बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारं तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतान्नाथं ज्ञानविज्ञानमोक्षदं तं सूर्यं जगतान्नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं
Ancient Hindu mantras are believed to be so powerful that merely listening to them releases far-reaching beneficial effects. Of these, mantras chanted in the morning are believed to banish worry, calm mental processes, and augment intellectual strength. The Shastras suggest that one should awake before sunrise and meditate on the morning mantras. Such meditation is said to enhance internal peace and tranquility and establish external serenity. For all those who seek the blessings of God and wish to be protected by celestial forces, the listening or meditating on morning mantras is the way of paying homage. This superb collection of spiritual mantras, culled from various religious texts, protects and soothes the mind, body, and soul. Om Shri Gurave Namaha. Om Shri Gurave Namaha. Om Shri Gurave Namaha. अखण्ड मण्डलाकारं व्याप्तं येन चराचरम् अखण्ड मण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे Tasmai Shri Gurave Namaha. Tasmai Shri Gurave Namaha. अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः Tasmai Shri Gurave Namaha. Tasmai Shri Gurave Namaha. नमोऽस्तु गुरवे तस्मै इष्टदेवस्वरूपिणे नमोऽस्तु गुरवे तस्मै इष्टदेवस्वरूपिणे यस्य वागमृतं हन्ति विषसंसारसङ्कुलम् तव तत्त्वं न जानामि तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशा
श्रीगुरवे नमः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। प्रातः स्मरामि हृदि संस्फुरदात्मतत्त्वम् सच्चित्सुखं परमहंसगतिं तुरीयम् यत्स्वप्नजागरसुषुप्तिमवैति नित्यम् तद्ब्रह्म निष्कलमहं न च भूतसङ्घः। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा आगच्छन्तु पवित्राणि स्नानकाले सदा मम। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। नमामि गङ्गे तव पादपङ्कजम् सुरासुरैर्वन्दितदिव्यरूपम् भुक्तिं च मुक्तिं च ददासि नित्यम् भावानुसारेण सदा नराणाम्। नन्दिनी नलिनी सीता मालती च मलापहा विष्णुपादाब्जसम्भूता गङ्गा त्रिपथगामिनी। भागीरथी भोगवती जाह्नवी त्रिदशेश्वरी 12 नामानि
स्नानकाले सदा स्मरेत्। प्रातः स्मरामि रघुनाथमुखारविन्दम् मन्दस्मितं मधुरभाषि विशालभालम् कर्णावलम्बिचलकुण्डलशोभिगण्डम् कर्णान्तदीर्घनयनम् नयनाभिरामम् कर्णान्तदीर्घनयनम् ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम्। कुर्वन्तु सर्वे मम सुप्रभातम्। कुर्वन्तु सर्वे मम सुप्रभातम्। भृगुर्वसिष्ठः क्रतुरङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः रैभ्यो मरीचिश्च वनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। कुर्वन्तु सर्वे मम सुप्रभातम्। कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरिपिङ्गलौ च सप्तस्वराः सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। कुर्वन्तु सर्वे मम सुप्रभातम्। कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवाः सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त
कृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम् कुर्वन्तु सर्वे मम सुप्रभातम् कुर्वन्तु सर्वे मम सुप्रभातम् पृथ्वी सगन्धा सरसास्तथापः स्पर्शी च वायुर्ज्वलनः स तेजाः नभः स शब्दं महता सहैते कुर्वन्तु सर्वे मम सुप्रभातम् कुर्वन्तु सर्वे मम सुप्रभातम् कुर्वन्तु सर्वे मम सुप्रभातम् इत्थं प्रभाते परमं पवित्रम् पठेत् स्मरेद्वा शृणुयाच्च तद्वत् दुःस्वप्ननाशस्त्विह सुप्रभातम् भवेच्च नित्यं भगवत्प्रसादात् वैन्यं पृथुं हैहयमर्जुनं च शाकुन्तलेयं भरतन्नलं च रामं च यो वै स्मरति प्रभाते तस्यार्थलाभो विजयश्च हस्ते बलिर्विभीषणो भीष्मः प्रह्लादो नारदो ध्रुवः षडेते वैष्णवाः प्रोक्ताः स्मरणं पापनाशनम् अश्वत्थामा बलिर्व्यासो हनूमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः सप्तैतान् स्मरेन्नित्यं मार्कण्डेयमथाष्टमम् जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः कुर्वन्तु सर्वे मम सुप्रभातम् कुर्वन्तु सर्वे मम सुप्रभातम् कुर्वन्तु सर्वे मम सुप्रभातम् कुर्वन्तु सर्वे मम सुप्रभातम् वक्रतुण्ड महाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। आदित्यादिनवग्रहाः शुभकरा मेषादयो राशयो
नक्षत्राणि सयोगकाश्च तिथयस्तद्देवतास्तद्गणाः मासाब्दा ऋतवस्तथैव दिवसाः सन्ध्यास्तथा रात्रयः सर्वे स्थावरजङ्गमाः प्रतिदिनं कुर्वन्तु नो मङ्गलम्। विद्यां देहि मुखे मनोहरतरां वाणीं तनोनैरुजम् पुत्रं चातिगुणोत्तरं च विभवम् वित्तान्यनन्तानि च कीर्तिं देहि सुधाम चारुललनां वाजीभराजीरथम् सौभाग्यं सकलं त्वदीयचरणे भक्तिं सदा निश्चलाम्। हरि ओम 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 हरि ओम
हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि प्रातस्मरामि भवभीतिहरम् सुरेशं गङ्गाधरम् वृषभवाहनम् अम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशम् संसाररोगहरं
हरमौषधम् अद्वितीयम्। प्रातः स्मरामि भवभीतिमहार्तिशान्त्यै नारायणं गरुडवाहनमब्जनाभम् ग्राहाभिभूतवरवारणमुक्तिहेतुम् चक्रायुधं तरुणवारिजपत्रनेत्रम् प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम्। सूर्यः शौर्यमथेन्दुरुच्चपदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुताम् शुक्रः सुखं शं शनिः राहुः बाहुबलं करोतु विपुलं केतुः कुलस्योन्नतिम् नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहाः। ब्रह्मा विष्णुश्च रुद्रश्च लोकपालगिरीश्वराः रक्षन्तु सर्वगात्राणि ललाटे तिलकीकृते। स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरो।
सरस्वती करमूले तु गोविन्द प्रभाते करदर्शनम् प्रातः स्मरामि गणनाथमनाथ बन्धुं सिन्दूरपूर परिशोभितगण्डयुग्मम् उद्दण्डविघ्न परिखण्डन चण्डदण्डम् आखण्डलादिसुरनायक वृन्द